नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। डेल्ही राज्ये समापन्नानां कर्षकप्रक्षोभाणां नवम्बर् मासस्य 26 दिने 5 वर्षं पूर्तीकरिष्यति। तद्दिने विवक्ष केन्द्रकर्मकर संघाश्च केन्द्रसर्वकारेण प्राबल्ये कृतचत्वार वृत्तिनियमान् विरुध्य राष्ट्रव्यापक प्रक्षोभान् कर्तुं निश्चिक्युः। केन्द्रसर्वकारेण आविष्कृताः चत्वारः वृत्तिनिर्णयाः कर्मस्वामिनां कृते अत्यन्तं प्रयोजनकराः, कर्मकराणां कृते विनाशकराश्च भवन्तीति तेषां कर्मकरसङ्घानां प्रधानम् आरोपणम्। अतः एव सङ्घटनाः संयोज्य नवम्बर् मासस्य 26 दिने प्रक्षोभणदिनं स्वीकृतवन्तः। कर्मदेशे असितपदकं धृत्वा प्रतिषेधयोगं च ते कृतवन्तः आसन्। भारतराष्ट्रस्य प्राथमिक व्यवसाय निक्षेप केन्द्रत्वेन अभिवृद्धिं प्राप्तुं राज्य व्यवसाय संघः विशन् 31,000 इति दीर्घवीक्षण पद्धत्याः रूपरेखा मन्त्री श्री पी राजीव महोदयः प्रादर्शयत्। व्यवसाय अन्तराळम्, इन्नोवेशन् हब् प्रभृतयः पद्धत्यः एतदर्थम् आगच्छेयुः। व्यावसायिक टौन्शिप् केन्द्राणि प्रत्येकनिक्षेप मेखलाश्च स्थापितुम् एकजालक क्लियरेन्स् सङ्घनियमः भेदगतिं कुर्यात्। भाविनः व्यावसायिक आवश्यकतार्थं युवजनान् सज्जीकर्तुं निजीय सार्वजनीन सान्निध्य मेखलायां नैपुण्यविकसन संरम्भ सर्वकलाश्च स्थापयेयुः। धन्यवादः।